इंद्रवज्रा छन्दः अस्माभिः अवलोकितम्। ततः परम् उपेन्द्रवज्र तत्रैव अग्रे अस्ति। उपेन्द्रवज्रा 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 जतजास्ततो गौ। उपेन्द्रवज्रा इति छन्दसः नाम अत्र जतजाः ततः परं गुरुद्वयं गौ गश्च गश्च गौ द्वौ गुरु इत्यर्थः। गह गौ गाः गह गौ द्वौ। जतजाः जगणः तगणः जगणः जश्च तश्च जश्च जतजाः ततः परं गौ गुरुद्वयम् अस्ति चेत् उपेन्द्रवज्रा तत् भवति जगणः तगणः जगणः गुरुद्वयम्। तर्हि एतत् एवं भवति। जगणः तगणः जगणः गुरुद्वयम्। यमाता राजभानसलगम् इति सूत्रं मनसि सर्वदा स्मर्तव्यमेव। जभान लघु गुरु लघु वर्णैः जगणः भवति। तगणः ताराज यमाताराज ताराज आदौ गुरुद्वयम् अन्ते एकं लघु। उल्टा जाता मस्ते। जभान जगणः तगणः जगणः पुनः गुरुद्वयम्। चतुर्षु पादेषु अपि एवमेव विन्यासः अस्ति चेत् उपेन्द्रवज्रा इति नाम। उपेन्द्रवज्रा इन्द्रवज्रयोः पार्थक्यं वस्तुतः महत् नास्ति। उपेन्द्रवज्रा छन्दसि प्रथमः वर्णः लघुः भवति। इन्द्रवज्रा छन्दसि प्रथमवर्णः गुरुः भवति। अन्यत् सर्वं समानम्। उदाहरणश्लोकः कः अस्ति? जितो जगत्येष भवभ्रमस्तैर्गुरूदितं ये गिरिशं स्मरन्ति उपास्यमानं कमलासनाद्यैरुपेन्द्रवज्रायुधवारिनाथैः। सुवृत्ततिलकस्य एतत् पद्यम् इति वदति। अतः वाल्मीकिरामायणे एतस्य छन्दसः सम्यक् प्रयोगः अस्ति। सुवृत्ततिलकतः श्लोकं ददाति। सुवृत्ततिलकं कस्य इति ज्ञायते वा? सुवृत्ततिलकं क्षेमेन्द्रस्य ग्रन्थः, छन्दोग्रन्थः एव। जितो जगत्येष भवभ्रमस्तैर्गुरूदितं ये गिरिशं स्मरन्ति उपास्यमानं कमलासनाद्यैरुपेन्द्रवज्रायुध वारिनाथैः। उपेन्द्रवज्रा इति छन्दसः नाम पद्ये अन्तर्भवति, लक्ष्यपद्येऽपि। लक्षणवाक्येऽप्यस्ति, लक्ष्यश्लोकेऽपि भवति। अर्थः अनपेक्षितः भवति। गुरूदितं गिरिशं ये स्मरन्ति तैः
एषः भवभ्रमः जगति जितः अस्ति। गुरूदितं नाम गुरुणा बोधितं। गिरीशं शंकरं शिवं ये स्मरन्ति, अथवा गुरूदितं गुरुवत् उदितं दृश्यमानम्, अथवा सत्यं गुरुवत् दृश्यमानम् इत्यपि वक्तुं शक्यते। गिरीशः नाम शिवः। गिरीशः गिरीशः इत्यपि शब्दः अस्ति, गिरीशः इत्यपि अस्ति। गिरीशो मृडः अमरकोशे। गिरीशः नाम यस्य गिरिः अस्ति सः गिरीशः। गिरौ शेते इति गिरिशायः इति रूपम्। पर्वतवान् इत्यर्थः। पर्वते वर्तते स सर्वदा गिरीशः। भवभ्रमः संसारभ्रमः तैः जितः। कैः? गुरूदितं गिरीशं ये स्मरन्ति, शिवं ये स्मरन्ति, तैः अयं संसारभ्रमः, संसारः अस्ति इति यः भ्रमः अस्ति, रज्जौ सर्पः अस्ति इति भ्रमः यथा तथा संसारः अस्ति इति यः अस्माकं भ्रमः अस्ति, सः भ्रमः गिरीशं स्मरद्भिः जितः। गिरीशः अपि कीदृशः अस्ति? कमलासनाद्यैः उपास्यमानः। कमलास्य आसनः नाम ब्रह्म। कमले सः तिष्ठति, उपविशति, आस्ते। कमलासनः विष्णुः इत्यादिभिः सेव्यमानः शिवः। उपेन्द्रवज्रायुधवारिनाथैः अपि। उपेन्द्रः नाम ज्ञायते वा भवद्भिः? उपेन्द्रः, उपेन्द्रः वामनः। उपेन्द्रः वामनः। इंद्रस्य भ्रातृत्वेन यदा उत्पन्नः सः सञ्जातः, तदा तस्य उपेन्द्रः, इन्द्रस्य निर्वचनम् अन्यथापि क्रियते। इन्द्रस्योपरि उपेन्द्रः इत्यपि क्रियते, किन्तु कश्यपस्य पुत्रो भूत्वा वामनः आसीत्। कश्यपस्य एव ज्येष्ठपुत्रः इन्द्रः। उपेन्द्रः इति नाम अस्य। उपेन्द्रः इति विष्णुः इत्यपि पारयन्तिकार्थः तथा भवति। वज्रायुधः इन्द्रः। वज्रम एव आयुधं यस्य सः वज्रायुधः। वारिनाथः वरुणः। तादृशैः उपास्यमानं गिरीशं शंकरं ये स्मरन्ति, तैः जगति अस्मिन् लोके संसारभ्रमः जितः। भवभ्रमः, भवः नाम संसारः। इति श्लोकस्य अर्थः। अत्र लक्षणं पश्यामः। जितो जगत्येष भवभ्रमस्तैः
गुरूदितं ये गिरिशं स्मरन् जी ह्रस्ववर्णः लघु तो दीर्घवर्णः गुरुः ज ह्रस्ववर्णः लघु संयुक्त वर्णात् पूर्ववर्ती वर्णः गुरुः दीर्घवर्णः गुरुः ह्रस्ववर्णः लघुः भवति भ लघुवर्णः व संयुक्तवर्णात् पूर्ववर्ती गुरुः भ्र लघुः म गुरुः संयुक्तवर्णात् पूर्ववर्ती दीर्घवर्णः अथवा पादान्त्यवर्णः गु ह्रस्ववर्णः रू दि तम ये गि रि शम स्म रन्ति पादस्य अन्तिमवर्ण अस्ति इति कारणात् गुरुः सन्ति अत्रापि जगणः आगतः तगणः द्वितीया अस्ति तृतीया पुनः जगणः गुरुद्वयम् सर्वेषु पादेषु एवमेव मात्रा विन्यासः दृश्यते अस्य उपास्यमानम् कमलासनाद्यैः उपेन्द्र वज्रायुध वारिनाथैः सर्वत्र समानतया मात्रा विन्यासः दृश्यते इंद्रवज्रा छंदसि अयम वर्णः गुरुवर्णः भवति प्रथमः वर्णः सर्वस्मिन् पादे प्रथमवर्णः गुरुः भवति अन्यत् सर्वं तत्र अत्र च समानं भवति जितो जगत्येष भवभ्रमस्तैः एकमस्माभिः स्मरणीयं परीक्षालेखने अत्र ग्रन्थस्थः श्लोक एव स्यादिति नास्ति लक्ष्यश्लोकः यः कश्चन भवति व्याकरणे तथा अस्ति वा इको यणचि शुद्ध्युपास्यः इत्येव लेख्यमित्यस्ति वा तथा नास्ति लक्ष्यलक्षणसमन्वयः एतेन ज्ञायते वा न वा इत्यत्रैव परीक्षा तस्मात् स्वीयः श्लोकः भवद्भिः कृतः एव श्लोकः लेखितुं शक्यः अथवा अन्यान्यग्रन्थस्थः श्लोकः अपि लेखितुं शक्यः महाकाव्यतः नाटकतः स्वीकृत्यापि श्लोकः लेखितुं शक्यः किन्तु लक्ष्यलक्षणसमन्वयः सम्यक् भवेत् तावदेव यतोहि शाकुन्तलनाटके भवद्भिः बहवः श्लोकाः दृश्यन्ते तेऽपि श्लोकाः स्वीकर्तुं शक्याः भगवद्गीताग्रन्थस्थाः स्वीकर्तुं शक्याः सम्यक् समन्वयः स्यात् उपेन्द्रवज्रा छन्दः एतच्छन्दः महाकाव्येषु दृश्यते सर्वत्र दृश्यते रजः प्रशान्तं सहिमोद्यवायुः वृष्टिकालस्य वर्णनमस्ति वाल्मीकिरामायणे तत्र एतदेव छन्दः प्रयुक्तः रजः प्रशान्तं सहिमोद्यवायुः इति प्रारम्भः भवति तत्रैव अधः अस्ति उपजातिः इति किञ्चित् छन्दः उपजातिः नाम द्वयोः छन्दसोः
मिश्रणं भवति। इदानीम् अस्माभिः द्वे छन्दसि दृष्टे, इन्द्रवज्र उपेन्द्रवज्र, एतयोः छन्दसोः ये पादाः सन्ति तेषां मेलनं कथञ्चिदपि मेलनं, पादानां मेलनं, गणानां मेलनं न, पादानां मेलनं कथञ्चिदपि वा अस्तु तस्य उपजातिः इति नाम भवति। तस्मात् लक्षणवाक्यमेवमस्ति, अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीयौ उपजातयस्ताः। उपजातिः नाम संकरजातिः। संकरजातिः यथा ब्राह्मणेन क्षत्रियस्त्रियाम् उत्पन्नः कः इति प्रश्नः भवति। ब्राह्मणेन ब्राह्मण्याम् उत्पन्नः ब्राह्मणः इति वक्तुं शक्यं, क्षत्रियेण क्षत्रियाण्याम् उत्पन्नः क्षत्रियः इति वक्तुं शक्यं, क्षत्रियेण वैश्यस्त्रियाम् उत्पन्नः कः संकरजातीयः इति भवति। तद्वत् द्वयोः मेलनं यद्भवति तदा उपजातिः इति भवति। जायते वर्णसंकरः इत्यादिकम् उक्तवान् खलु, वर्णसंकरः, तथा अत्र संकरः भवति, मिश्रणं भवति। अत्र मिश्रणं यदा भवति तदा पदार्थः भिन्नः इति वक्तव्यम्। मिश्रणे सति भेदः भवति। पूर्वं तत्र शर्करा, क्षीरम्, अन्नादि किमपि धान्यं पृथक् पृथक् भवति, जलं वा। परं मिश्रणं यदा भवति तदा पायसम् इति सिद्ध्यति। तत् पुनः शर्करा इत्यपि वक्तुं न युक्तं, क्षीरम् इत्यादि रूपेण अपि वक्तुं न युक्तं। पायसम् इति व्यवहारः मिश्रितस्य अन्य वस्तुरूपेणैव व्यवहारः भवति लोके, तथा अत्रापि द्वयोः छन्दसोः मेलनेन महाकाव्यानि कृतानि, शिष्टैः तथा व्यवहारः कृतः अस्ति। तस्मात् तथा लक्षणं लिखति एषः। यत्र कुत्रापि मिक्सिंग् नास्ति। उपजातिच्छन्दस्य इन्द्रवज्रोपेन्द्रवज्रयोर्मेलनं वंशस्थछन्दसः मेलनमस्ति। वंशस्थछन्दसः अपि मेलनम् तत्र कुत्रापि न क्रियते। अनुष्टुप् छन्दसः एकः पपादः, शार्दूलविक्रीडितस्य एकः पादः इति न भवति। शिष्टाः तथा ग्रहणं न कृतवन्तः। लोकेपि अत्यन्तं पृथक्भूत प्राणिनां जातिः न भवति। हाइब्रिड जातिः इत्येतत् क्रियते इदानीं जर्सी इत्यादि रूपेण। तत्र व्याघ्रादीनां जातिः गवि उत्पत्तुं न शक्नोति। तथा एव शिष्टाः तत् सर्वम् औचित्येन गृहीत्वा एव तथा कृतवन्तः। सग्धरा शार्दूलकृतोऽपि नास्ति खलु। द्रष्टव्यम्। अहं तु क्वापि न दृष्टवान्। द्रष्टव्यं सः किमर्थं तथा लिखितवान्, कुत्रचिदस्ति वा शार्दूलविक्रीडितछन्दसः अथवा स्रग्धराछन्दसः लक्षणे कुत्रचित् एवमेव। यतोहि अत्र उक्तवान् अनन्तरोदीरितलक्ष्मभाजौ। अनन्तरोदीरितलक्ष्मभाजौ नाम इतः पूर्वं ययोः छन्दसोः लक्षणमुक्तं तल्लक्षणान्वितौ पादौ
तल्लक्षणान्वितौ पादौ लक्ष्मा नाम लक्षणम् अनन्तरोदीरित अव्यवहित पूर्वम् उक्तौ उक्तम यत् लक्षणद्वयम् इन्द्रवज्रोपेन्द्रछन्दसोः लक्षणम् तल्लक्ष्मभाजौ लक्ष्मवन्तौ इत्यर्थः लक्षणयुक्तौ यदीयौ पादौ उपजातयः अर्थकारः किं कृतवान् इन्द्रवज्रोपेन्द्रवज्रयोः सम्मेलनम् उपजातिः तथैव फलति तत् इन्द्रवज्रोपेन्द्रवज्रयोः सम्मेलनम् सम्मिलनम् इति न भवति सम्मेलनम् तत्र स्तोत्रे किं स्तोत्रमिति जानाति वा भवान् कस्य स्तोत्रम् सम्प्रति मास्तु कश्चन प्राचीनः वा एवं कश्चन प्राचीनः चेत् पूर्वं दृष्ट्वा वा किमपि कृतवान् इति वक्तुं शक्यते प्रायः तथा न भवति अहं तु कुत्रापि न दृष्टवान् इदानीं प्रथमतया अहं शृण्वन्नस्मि शार्दूलविक्रीडितमत्येव स्रग्धराच्छन्दसोः मेलनम् उपजातयः अस्य उदाहरणश्लोकं दत्तवान् एषः कालिदासीय श्लोकः सर्वत्र कालिदासीय श्लोकमेव ददाति सूरततिलकता अन्यथा अप्रसिद्धं श्लोकं ददाति प्रसिद्धाः श्लोकाः सन्ति भवतां ग्रन्थे कः श्लोकः अस्ति स एव अस्ति ततः सुनन्दा समानग्रन्थः कः श्लोकः अस्ति भिन्नः श्लोकः अस्ति चतुर्दश श्लोकाः भेदाः सम्भवन्ति मिक्सिंग भवति तत् कथञ्चिदपि मिक्सिंग भवति यथा इन्द्रवज्र एवं चत्वारः पादाः भवन्ति प्रथमम् इन्द्रवज्र परम् उपेन्द्रवज्र इन्द्रवज्र उपेन्द्रवज्र एवं वा मेलनं भवति अथवा इन्द्रवज्र एव कंटिन्यू पादत्रयं यावत् उपेन्द्रवज्र अन्ते उपेन्द्रवज्र एव पादत्रयम् अन्ते इन्द्रवज्र अथवा उपेन्द्रवज्र पादद्वये अत्र इन्द्रवज्र पादद्वये भवति एवं कथञ्चित् मेलनम् तत् भिन्नं भिन्नं मेलनं भिन्न जातिरूपेण स्वीकरणीय अतः उपजातयस्ताः लक्षणवाक्ये उक्तं ताः उपजातयः इत्युक्तम् उपजाति मिक्सिंग किमपि इत्युच्यते मिक्सिंग मिक्स्ड संक्षेपेण तथा व्यवहारः क्रियते उपजाति छन्दसः प्रयोग एव इन्द्रवज्रादि छन्दसाम् अपेक्षया उपजाति छन्दसः एव प्रयोगः आधिक्येन दृश्यते महाकाव्येषु कुमारसम्भवस्य प्रारम्भ एव तथा अस्ति तो ही पद्य रच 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 रचनायाम् अस्य छन्दसः सौविध्यमस्ति किञ्चित् तस्मादेवं परिग्रहणम् अस्ति अस्य
कालिदासस्य श्लोकं ददाति एषः। ततः सुनन्दा वचनावसाने लज्जां तनूकृत्य नरेन्द्रकन्या दृष्ट्या प्रसादामलया कुमारं प्रत्यग्रहीत संवरणसृजेव। षष्ठसर्गस्थः अयं श्लोकः रघुवंशे। सुनंदा इंदुमत्याः सखी भवति। इंदुमती नाम काचित् राजकन्या। स्वयंवरः तस्याः प्रचलति। स्वयंवरे बहुभ्यः देशेभ्यः युवकाः समागताः सन्ति, क्षत्रियाः युवकाः। अजः इति सूर्यवंशीयः युवकः अपि तत्र अस्ति। दिलीपस्य पुत्रः सः, न रघोः पुत्रः अजः। दिलीपस्य पुत्रः रघुः, रघोः पुत्रः अजः। अजः गतवान् तत्र। एकैकमपि कुमारं दृष्ट्वा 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 सा अग्रे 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 गच्छति। इंदुमती स्वयंवरकन्या सा भवति, वधूः। राजकुमाराणां परिचयं कारयति सुनंदा इति सखी। एकैकमपि फैल् भवति, तत् फैल् स्वीकृत्य तत् वर्णयति। अयम् ईदृशः ईदृशः अस्ति, अस्य प्रशस्तिः, डिग्री, PhD जातम्, एवं किमपि तज्जानाति तज्जानाति, तबला जानाति, एवं रूपेण। JRF अस्ति अस्य। प्रोफैल् सर्वं परिचाययति। तत् श्रुत्वा सा तं पश्यति, सः मास्तु इति चेत् अग्रे गच्छति। कालिदासः सम्यक् वर्णितवान्। युवकः अपि सम्यक् अस्ति, कुलं सम्यक् अस्ति, तस्य दक्षता, विद्या, बुद्धिः सर्वं सम्यक् अस्ति। अथापि त्यजति। किमर्थं? भिन्न रुचिर्हि लोकः। लोकः यः अस्ति तस्य टेस्ट् भिन्नं। सम्यक् अस्ति चेदपि न स्वीक्रियते। टेस्ट् भिन्नं। तिरस्कारः इति न भावः। तत् यत् टेस्ट् अस्ति तद्दृष्ट्या तत् सम्यक् न भवति। तत् वस्तु सम्यक् एव अस्ति। वस्त्रापणे तथा एव भवति। वस्त्राणि नाना विद्यन्ते, किन्तु अस्माभिः यत्किञ्चित् वस्त्रं स्वीक्रियते, अन्यत् न स्वीक्रियते इति सर्वं सम्यगेव नास्ति इति न भावः। रुचिः भिन्ना। ततः सुनंदा वचनावसाने, सुनंदायाः वचनस्य समाप्तौ नरेन्द्रकन्या अर्थात इंदुमती लज्जां तनूकृत्य, लज्जां स्वल्पीकृत्य इत्यर्थः। लज्जा महती आसीत्, लज्जामिदानीं तनूकृत्य, स्वल्पीकृत्य, कृशीकृत्य, प्रसादामलया दृष्ट्या कुमारं प्रत्यग्रहीत। प्रसादः नाम प्रसन्नता, सुप्रसन्नता, सुप्रसन्न भावः। सुप्रसादेन अमलया निर्मलया दृष्ट्या अवलोकनेन तवा नेत्रेण कुमारं अजं प्रत्यग्रहीत, स्वीकृतवती। तं द्रष्टुमपि पूर्वं सा न शक्ता। इदानीं लज्जां तनूकृत्य प्रसन्न दृष्ट्या तं प्रत्यग्रहीत। प्रसन्न दृष्टिः कीदृशी आसीत्? संवरणस्रक् इव। संवरणस्रक् नाम वर्णमालिका, मालिका। परिणये तथा क्रियते खलु। पतिपत्न्योः परस्परं माला विनिमयः क्रियते। मालिकां पतिः पत्न्याः कंठे स्थापयति, पत्नी पत्युः कंठे स्थापयति। सा संवरण मालिका। संवरण स्रक्, स्रक् नाम मालिका। निर्मल दृष्ट्या कुमारं प्रत्यग्रहीत।
निर्मल दृष्टि कीदृशी आसीत् सौवर्णस्रक्किव आसीत् संवर्णस्रजा इव प्रसाद शुभ्र दृष्ट्या कुमारं प्रत्यग्रहीत्. ब्यूटिफुल वर्णनं कालिदासस्य. प्रत्यग्रहीत् संवर्णस्रजेव. श्लोकस्य अर्थः अत्र ततः सुनन्दा वचनावसाने ततः सुनन्दा वचनावसाने लज्जां तनूकृत्य नरेन्द्रकन्या. पादद्वयेन अलमस्माकं. ततः इत्यत्र लघुः गुरुः लघुः ततः सुनन्दा गुरुः गुरुः लघुः गुरुः न लघुः गुरुः लघुः गुरुद्वयम्. अत्र लज्जा संयुक्तवर्णात् पूर्ववर्ती गुरुः अस्ति. गुरुः अस्ति. त संयुक्तवर्णात् पूर्ववर्ती कृकारः गुरुः लघुः लघुः गुरुः लघुः संयुक्तवर्णात् पूर्ववर्तित्वात् गुरुः. अत्र गणविभागः एवं जातः. त्रिभिः वर्णैः एकः गणः सिद्ध्यति. इदानीं किं जातमत्र? प्रथमं अत्र जगणः दृश्यते. तगणः जगणः गुरुद्वयम्. अत्र जगणः नास्ति, तगणः. अन्यत् सर्वं समानं, तगणः एव. जगणः गुरुद्वयम्. तर्हि इन्द्रवज्राछन्दसः लक्षणम् अत्र अन्वयेत्. स्यादिन्द्रवज्रा यदि तौ जगौ गः. तगणद्वयं प्रारम्भे स्यात्. तगणद्वयम् अत्र अस्ति. पुनः जगणः गुरुद्वयम्. इन्द्रवज्राछन्दसः लक्षणम् अस्मिन् पादे संगच्छते. उपेन्द्रवज्राछन्दसः लक्षणम् अस्मिन् पादे संगच्छते. पुनः दृष्ट्या प्रसादामलया इत्यत्रापि इन्द्रवज्राछन्दसः लक्षणमेव अस्ति. प्रत्यग्रहीत् इत्यत्रापि इन्द्रवज्राछन्दसः लक्षणमेव अस्ति. एतदेव अत्र ज्ञेयमस्ति. पादस्य आदौ गुरुवर्णः अस्ति चेत् अत्र इन्द्रवज्राछन्दः, गुरुवर्णः नास्ति चेत् उपेन्द्रवज्राछन्दः. अस्त्युत्तरस्यां दिशि देवतात्मा इन्द्रवज्राछन्दसः लक्षणमस्ति. अस्त्युत्तरस्याम् इत्यत्र अवर्णः यः अस्ति संयुक्तवर्णात् पूर्ववर्ती गुरुः. हिमालयो नाम न गाधिराजः इत्यत्र हिकारः लघुः जातः. हिमालयो नाम उपेन्द्रवज्राछन्दसः पादः उपजातिः. कथञ्चित् मिक्सिंग् एवमेव स्यादिति नास्ति. मिक्सिंग् अन्यान्यरूपेणापि सम्भवति. गणानां मिश्रणं न, पादानां मिश्रणं. गणानां मिश्रणं चेत् कथञ्चिदपि स्यात् कदाचित्. तगणः अत्रत्यः तगणः स्वीक्रियते. अत्र पुनः भवतु तथा नास्ति पद्यम्. अथवा जगणः तगणः भवतु इत्यपि नास्ति. गणानां मिश्रणं न, पादानां मिश्रणम्. अखण्डपादः एव स्वीकरणीयः भवतु. ततः सुनन्दा वचनावसाने लज्जां तनूकृत्य नरेन्द्रकन्या दृष्ट्या प्रसादामलया कुमारं प्रत्यग्रहीत् संवर्णस्रजेव.
उपजाति छन्दसः प्रयोगे कालिदासः एव निपुणः, तथा अन्यः न दृश्यते। एतत् छन्दः बाहुल्येन प्रयुक्तवान् कालिदासः, तो बहु सम्यक् अस्ति एतत्। अस्माकम् अग्रिमं छन्दः भवति रथोद्धता। रथोद्धता नास्ति वा अत्र? अस्ति, पेज नंबर 71 मध्ये अस्ति। अत्र अस्मिन् ग्रन्थे रान्नराविह रथोद्धता लघौ, ब्यूटिफुल छन्द। वंशस्थम अपि अस्ति, पश्यामः, सर्वमपि मिक्स् भवति, न क्लेशः। वंशस्थम अपि अस्ति। वंशस्थम जगती छन्दसि अन्तर्भवति। स्रग् अस्माकमत्र रथोद्धता स्वागता इति छन्दोद्वयमस्ति। रथोद्धता छन्दस्य लक्षणं रान्नराविह रथोद्धता लगौ। किं जातं? रगणः नगणः रगणः नगणः रगण राथ रगणात् परं नरौ नगणः रगणश्च रगणात् परं नगणः रगणश्च रान्नराविह रथोद्धता लगौ। पुनः लघुः गुरुद्वयम् न गुरुः लघुः गुरुः लगौ। रान्नराविह रथोद्धता लगौ। पश्यामः अस्य अर्थः कीदृशः अस्ति। तथैव रगण नगण रगणैः लघु गुरुभ्यां रथोद्धता। एकादश अक्षराणि भवन्ति वा? भवन्ति। एकादश अक्षराणि एव भवन्ति। रात् नाम रगणात् परम् इत्यर्थः। रः रौ राः रं रौ रान् रात् पञ्चमी। नरौ नश्च रश्च नरौ। नरः नाम मानव इत्यर्थः अत्र नास्ति। इह लगौ भवति चेत् रथोद्धता इति छन्दः। महाभारतेऽपि अस्य छन्दसः प्रयोगः दृश्यते, भागवतेऽपि अस्य छन्दसः प्रयोगः दृश्यते। प्राचीनमेव छन्दः, बहु सुन्दरः। श्लोकं कं वदति एषः? किं त्वया सुभटदूरवर्जितं नात्मनो न सुहृदां प्रियं कृतं यत् पलायनपरायणस्य ते याति धूलिरधुना रथोद्धता। समीचीनाः श्लोकाः सन्ति। ईदृशं श्लोकं नाट्यशास्त्रश्लोकः इति वदति। रथोद्धता इति शब्दः आगच्छति पद्ये।
पादद्वयं पश्यामः, सर्वे पादाः समानाः अत्र। किं त्वया सुभट दूरवर्जितम् नात्मनो न सुहृदां प्रियं कृतम्। किम सानुस्वारवर्णः गुरुः, त्व लघुवर्णः, या दीर्घवर्णः गुरुः, सुभाट सर्वे वर्णाः लघवः, दू दीर्घवर्णः, गुरुः भवति लघुः, वर्जित इत्यत्र वकारः ह्रस्वः अस्ति वस्तुतः, किन्तु संयुक्तवर्णात् पूर्ववर्ती गुरुः, जिकारः लघुः, सानुस्वारः गुरुः। नात्मानो दीर्घः लघुः एषः भवति, एषः दीर्घः अस्ति गुरुः। रगणः भवति यमाता राजभानसलगम् इति सूत्रे यमाता राजभा, राजभा तर्हि राजभा गुरु लघु गुरु एवं स्यात्। तथा अस्ति वा? तथा अस्ति। रगणः। नगणः यमाता राजभानसलगम् इत्यत्र न स ल लघुत्रयम् तथैव अस्ति। पुनः रगणः लघुः गुरु। संगच्छते, लक्षणं संगच्छते। कविः सम्यगेव पद्यं कृतः। किं त्वया सुभट दूरवर्जितं नात्मनो न सुहृदां प्रियं कृतं यत् पलायन परायणस्य ते याति धूलिरचुना रचोद्धता। बहु सुंदरम छंद है। कुमार संभव काव्ये अष्टम सर्गे इदं छंदः प्रयुक्तः। रघुवंश काव्ये एकादश सर्गे इदं छंदः प्रयुक्तः। शिशुपालवधे बहुत्र प्रयुक्तमस्ति। विशिष्य एतेन छन्दसा 14 सर्गः कुमार शिशुपालवधे सर्वे कवयः कुर्वन्ति अस्मिन् छन्दसि। ब्यूटिफुल छन्दः। किं त्वया सुभट दूरवर्जितं नात्मनो न सुहृदां प्रियं कृतं यत्पलायन परायणस्य ते याति धूलिरधुना रथोद्धता। शिशुपालवधे अस्य बहु सम्यक् प्रयोगः। कुमारसम्भवेपि शृङ्गारवर्णन सर्गः एतेन छन्दसा विरचितः। शिवपार्वत्योः शृङ्गारस्य वर्णनम् एतेनैव छन्दसा। दर्पणेषु परिभोगदर्शिनी किं किं कानि कानि न चकार लज्जया। किमपि अस्ति कानि कानि न चकार लज्जया। किं त्वया सुभट दूरवर्जितमिति श्लोक एवं शिशुपालवधे
इत्थमत्र विततक्रमे क्रतौ धर्म जन्म इत्थमत्र विततक्रमे क्रतौ इत्थमत्र विततक्रमे क्रतौ वीक्ष्य धर्ममत धर्मजन्मना अर्घदानमनुचोदितो वचः सभ्यमभ्यथित शन्तनो सुतः किन्न वेत्सि करणीय वस्तुषु यत्तथापि न गुरून्न पृच्छसि त्वं क्रमोऽयमिति तत्र कारणम् आभजन्ति गुणिनः पृथक् पृथक्. ब्यूटिफुल पद्य. दत्त इत्यभवदत्रिगोत्रजः. तत्रैव बहु सम्यक् वर्णनं क्रियते. यज्ञवर्णनं चलति, राजसूययागवर्णनं, तत्र एतस्य छन्दसः प्रयोगः कृतः. कश्चन श्लोकः अस्ति खलु, स्तोत्रश्लोकः अस्ति खलु, बाष्पवारि परिपुल्ललोचनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपुल्ललोचनं मारुतिं नमत राक्षसान्तकम्. रथोद्धता. कालिदासः शृङ्गारवर्णने एतच्छन्दः प्रयुक्तः. कालिदासः छन्दः प्रयोगे निपुणतमः स एव. बहु सम्यक् दृश्यते. भवन्तः पद्यं कुर्वन्तु, अत्र पद्यं स्वयम् उत्पद्यते. मूमेण्ट् एव तथा अस्ति. इत्थमत्र विततक्रमे क्रतौ वीक्ष्य धर्ममत धर्मजन्मना अर्घदानमनुचोदितो वचः सभ्यमभ्यथित शन्तनो सुतः. स्नातकं गुरुमभीष्टमृत्विजं संयुजा च सह मेदिनीपतिम् अर्घभाज इति कीर्तयन्ति षट् ते च ते युगपदागता स्वयं. मत्कुणाविव पुरा परिप्लवौ. सा सर्ग एव बहु सम्यक् अस्ति. शिशुपालवधे इदानीं सर्वं विस्मृतं. पूर्वं सर्वं मम कण्ठे आसीत्. इदानीं प्रायः 7-8 वर्षेभ्यः इतः सर्वं विस्मृतं. पञ्चमहाकाव्यं सर्वं मम कण्ठे आसीत्. भगवद्गीताकण्ठपाठः भवद्भिः यथा क्रियते तथा काव्यकण्ठपाठः मया कृतः आसीत्. पुनः पुनरवलोकनं न भवति चेत् न तिष्ठति. इदानीमपि ग्रन्थं विना अहं पूर्वं पश्यामि चेत् ग्रन्थं विना एव पाठं करोमि. पञ्चमहाकाव्येषु यत्किञ्चित् यः कश्चन सर्गः भागः भवति एकवारं द्रष्टव्यं पूर्वम्. एवमस्ति, ततः परं स्मरामि. महाकाव्यानाम् अध्ययनं विना प्रयोगपाण्डित्यं न भवति. तव पुनः शब्दज्ञानं, कस्य शब्दस्य कः अर्थः, कस्मिन् अर्थे प्रयुज्यते अयं शब्दः, तद् बहु मुख्यमस्ति. महाकाव्यकण्ठपाठः करणीयः. तो हि शिष्टप्रयोगः तत्र अस्ति. कालिदासादिभिः प्रयोगः क्रियते, शिष्टप्रयोगः. कुमारसम्भवे कालिदासः त्रयम्बकं वीक्ष्य, त्रयम्बक इति शब्दं प्रयुङ्क्ते.
त्रयंबक इति शब्दः वेदे प्रयुज्यते। लौकिकसंस्कृते त्र्यंबक इति वक्तव्यं। त्रीणि अम्बकानि नेत्राणि यस्य सः त्र्यंबकः, त्रयंबक इत्यपि प्रयुज्यते। अर्थात् कालिदासस्य काले त्रयंबक इति शब्दः लौकिकसंस्कृतेऽपि साधुः इति आसीत्। अग्रिमकाले तथा न जातम्। महाकवीनां काले कीदृशाः प्रयोगाः? व्यापारयामास विलोचनानि इत्यस्ति। व्यापारया इति लिखति। व्यापारयामास विलोचनानि एवं भवति। तत्र व्यापारयामास इत्यस्ति खलु, सः कदाचित् किं करोति? व्यापारया तत्र निजाम अत्र न सम्यक् भवति। व्यापारया व्यापारयां तत्र दृशं स आस। व्यापारयामास व्यापारयाम् इत्युक्त्वा तत्र आस इति प्रयुङ्क्ते। भारवी अपि इत्थं कृतः, केवलं कालिदासः न। तस्मिन् काले तथा प्रयोगप्रसिद्धिः। एवं प्रयोगः कृतः अस्मात् क्रियते शिष्टप्रयोगाय। इदानीं कर्तुं शक्यते वा न वा इति चिन्तनीयं, किन्तु तैः कृतः प्रयोगः दोषः इति केनचिदपि न उच्यते, मल्लिनाथः अपि न उक्तवान्। तस्मिन् काले प्रसिद्धिः आसीत्। तत्कालीनाः जनाः शिष्टाः एव तथा इच्छन्ति स्म। अन्यथा इच्छन्ति चेत् अन्यथा भवति। लोके यथा शब्दप्रयोगः अस्ति तथास्ति तस्य शब्दस्य स्वरूपसंरक्षणं व्याकरणस्य कार्यं। तावदेव व्याकरणकार्यं। किन्तु शिष्टाः इत्थं शब्दं प्रयुञ्जते, प्रयुक्तवन्तः पूर्वं। तत्काले तथा प्रसिद्धिः आसीत्। अन्यथा भारवीः अपि तथा न प्रयुङ्क्ते। भारवेः काव्ये अपि इत्थमेव अस्ति। व्यापारयामास विलोचनानि इत्यत्र अत्र दृशम् इति कृतवान्, दृशः इति कुर्मः, विलोचनानि इत्यस्ति खलु, स एव अर्थः। मया उल्टा क्रियते इदानीं। कालिदास इत्थं करोति बहुत्र, भारवी करोति। तथैव सर्वत्र अस्ति। यथा सृष्टिकर्ता सम्प्रति प्राणिनः सर्वे मुखेन खादन्तु इति इष्टवान्। सर्वे इदानीं प्राणिनः मुखेन भुञ्जते। कस्यांश्चित् सृष्टौ भगवान् यदि प्राणिनः अस्यां सृष्टौ कर्णेन खादन्तु, सर्वे कर्णेन खादन्ति। भगवान् यथा इच्छति तथा। भगवन्तः शब्दे भाषायां जनाः शिष्टाः